जय श्रीमन्नारायण। उत्तर अमेरिकायां अर्कन्सा नगरे बेंटनविल क्षेत्रे स्थित श्री रामानुजदास श्रीमन् वेणुगोपाल महोदयः भगवद्गीतायाः भाष्यं दत्तवान्। इदानीं तस्य भाष्यं संस्कृतभाषायां शृण्वन्तु। तृतीयोऽध्यायः कर्मयोगः षोडश श्लोकः। एवं प्रवर्तितं चक्रं नानुवर्तयतीह यः अघायुः इन्द्रियारामो मोघं पार्थ सजीवति ॐ। गीताचार्यः श्रीकृष्णपरमात्मा सार्जुनम् अस्मान् सर्वान् कर्मयोगं शिक्षयति। परमात्मा वदति, अर्जुन ये मया निर्मितं चक्रं न अनुसरन्ति, ये तेभ्यः दत्तं स्वदायित्वं न निर्वहन्ति, तथा ये कामोपभोगार्थमेव जीवन्ति, ये ते जनाः महापापिनः इति ज्ञाताः। पृथिव्यां तेषां जीवनं व्यर्थमेव। एवं परमात्मा स्व अननुमोदनं तेभ्यः प्रकटयति, ये भगवता निर्मितं कर्मचक्रात् दत्तं स्वदायित्वं न पूरयन्ति। इदानीं वयम् अस्मिन् कर्मचक्रे अस्माकं दायित्वं किं भवति इति सावधानतया अवगन्तुं प्रयत्नं कुर्मः। पुनः चक्रस्य प्रवर्तनं यत्र भवति तत्रैव प्रतिष्ठः अपि भवति। चक्रस्य प्रवर्तनम् अवसानं च भूते एव भवति। शरीरस्थो आत्मा एव भूतम् इति ज्ञायते। अर्थात् परमात्मा एतत् जीवचक्रं जीवैः सह प्रारम्भं कृतवान्। प्राणिनाम् उत जीवानाम् उत्पादनार्थं किम् आवश्यकम्? भोजनम्। पर्जन्यात् अन्नं भवति, यज्ञात् वृष्टिः भवति, यज्ञः कर्मोद्भवः भवति, कर्माणि शरीरोद्भवानि भवन्ति। किं शरीरम्? आत्मना सम्बद्धं शरीरं भूतम् उत जीवः इति ज्ञायते। जीवचक्रं भूते समाप्तं भवति। जीवचक्रं भूते न समाप्तं भवति चेत् तत् जीवचक्रमेव न भवति। अस्मिन् जीवचक्रे सर्वाणि शरीराणि यज्ञाश्रितानि इति वयं जानीमः। ये स्वदायित्वं न कुर्वन्ति ते महापापिनः भवन्ति, तथा तेषां जीवनं व्यर्थं भवति इति परमात्मा वदति। यज्ञः अस्माकं दायित्वं भवति। श्रीमन्नारायणस्य कृते यत् किमपि सेवां करोषि तदेव यज्ञं भवति। तथागतयज्ञेन सह परमात्मा अग्नेः एवं घृताहुतेः महत्त्वं वर्णयति। वयमेव यज्ञं कर्तुम् उत्तरदायकाः स्मः, येन वृष्टिः भवति, वृष्टिना अन्नं सम्भवति, तथा अन्नेन जीवानां पोषणं भवति। एवं वयम् अस्मिन् जीवचक्रे परमात्मना दत्तं दायित्वं पूरयामः। वयं सर्वे यज्ञान् कुर्मः, कदापि पापिनः न भवेम। अत्र
भुवि भारभूताः न भवेम। श्रीमद्भगवद्गीतायाः सारांशः अष्टप्रतिज्ञाः च। श्रीकृष्णपरमात्मना भगवद्गीतायाः अष्टादशे अध्याये पञ्चषष्टिश्लोकात् सप्ततिश्लोकेषु अष्टविषयाः गीतायाः सारांशरूपेण उक्ताः सन्ति। श्रीकृष्णः वदति, एतेषाम् अष्टविषयाणाम् अनुसारिणः एव मम प्रियाः, अहं तान् सर्वथा रक्षिष्यामि इति। श्रीकृष्णपरमात्मनः सम्पूर्णां भगवद्गीतां श्रुत्वा अर्जुनः वदति यत्, करिष्ये वचनं तव, इत्युक्ते हे कृष्ण, भवान् यथा वदति तथैव करिष्यामि। अत एव श्रीकृष्णः सर्वविधसाफल्येन जयेन च अर्जुनम् अनुगृहीतवान् अस्ति। वयमपि एतान् अष्टविषयान् अनुसरेम इति प्रतिज्ञां कुर्मः। अस्य वचनस्य अपेक्षया अन्यपूजा, तपः, यज्ञः किमपि नास्ति एव। एताः अष्टप्रतिज्ञाः स्वमनसि हृदये च धारयन्तु। एतया प्रतिज्ञया श्रीकृष्णस्य प्रीतं मुखं वयं पश्येम। इदानीम् अस्माकम् अष्टप्रतिज्ञाः। भो श्रीमन्नारायण, यथा सूचितं भवता अहं सदा भवन्तं ध्यायामि। भो श्रीमन्नारायण, यथा उपदिष्टं भवता अहं सदा भक्तो भवामि। भो श्रीमन्नारायण, भवान् यावत् तृप्तिः भवेत् तावत् भवन्तं सेविष्ये। भो श्रीमन्नारायण, मम महती विश्वासः यत् अहं भवतः भक्तोऽस्मि। बद्धाञ्जलि भूत्वा भवन्तं सदा वन्दे। भो श्रीमन्नारायण, अहं भवतः वचनानि स्मरामि, मामेकं शरणं व्रज। भो श्रीमन्नारायण, भवतः चरणे एव आगतोऽस्मि। भो श्रीमन्नारायण, पुनः स्मरामि भवतः वचनं, मा शुच, अहं कदापि न दुःखो भवामि। भो श्रीमन्नारायण, श्रीमद्भगवद्गीताम् अस्मभ्यं दत्त्वा अस्मान् सर्वान् अनुगृहीतवान् अस्ति। प्रतिदिनं भगवद्गीतायाः एकं श्लोकं वा शृणोमि उत वदामि इति प्रतिज्ञां करिष्ये। भो श्रीमन्नारायण, सर्वेभ्यः मानवेभ्यः भगवद्गीता भवता अनुगृहीता अस्ति। अज्ञातेभ्यः जनेभ्यः अपि एतां भगवद्गीतां नेतुं यतिष्ये। भो श्रीमन्नारायण, यथा भवता उक्तं तथा करिष्ये। यथा भवतः इच्छा तथैव आचरणं करिष्ये। भवतः एव सेवां करिष्ये। यदि एवं श्रीमन्नारायणस्य वचनं पालयेम तर्हि तदेव प्रत्येकस्य पूजा भविष्यति। पूर्णविश्वासेन पुनः प्रतिज्ञां कुर्मः, भो श्रीमन्नारायण, करिष्ये वचनं तव। एवं प्रवर्तितं चक्रं नानुवर्तयतीह यः अघायुः इन्द्रियारामो मोघं पार्थ सजीवति। ॐ एवं प्रवर्तितं चक्रं नानुवर्तयति हयः अघायुरिन्द्रियारामो मोघं पार्थ सजीवति। ॐ श्रीमन्नारायण, करिष्ये वचनं तव,
सर्वं श्रीकृष्णार्पणमस्तु। जय श्रीमन्नारायण। जय श्रीमन्नारायण। सर्वेभ्यः भक्तेभ्यः एका प्रार्थना। अस्माकं जीवने वयं सदा सपदि प्रतिफलम् इच्छेम। तदर्थम् एकं निमेषं वा दत्त्वा वयं नारायणास्त्रं पठेम। नारायणास्त्रं प्राप्तुम् अन्तर्जाले www.narayanastram.org गत्वा तत्र पञ्चिकायां स्वनाम एवम् ईमेल् सङ्केतं यच्छति चेत् तत्र नारायणास्त्रं पुस्तकरूपेण अर्थात् PDF रूपेण मिलति। तस्मिन् एकः रामायणश्लोकः, गीताश्लोकः एवं विष्णोर्नाम च सन्ति। एतत् त्रयमपि मिलित्वा नारायणास्त्रं कथ्यते। प्रत्येकः श्लोकत्रयाणां विविधसंयोगं प्राप्नोति। यदा प्रत्येकः नारायणास्त्रश्लोकं 24,000 भक्तैः सह पठति अथवा शृणोति तदा सम्पूर्णं रामायणपारायणस्य एकमण्डलं, श्रीमद्भगवद्गीतापारायणस्य 33 मण्डलं, श्रीविष्णुसहस्रनामस्तोत्रस्य 24 मण्डलं च समापनं भवेत्। प्रतिदिनं यदि एवं क्रियते तर्हि अद्भुत एवं विशेषपरिणामः भवति। अतः भवन्तः एवं भवतः कुटुम्बजनाः अपि सपदि नारायणास्त्रं प्राप्नुवन्तु इति प्रार्थये। जय श्रीमन्नारायण।